एकं द्वे त्रीणि चत्वारि पञ्चादयौ दीरिताः एकत्वादिविवक्षायां संख्यावाचकसंज्ञकाः। अतः भवन्तः अधुना वक्तुं शक्नुवन्ति यत् संज्ञाशब्दाः के भवन्ति। उत्तमम्। येन शब्देन कस्यचित् व्यक्तेः वस्तुनः स्थानस्य भावस्य वा बोधः भवति सः संज्ञाशब्दः इति कथ्यते। यथा तरुणः, लता, सुखम् इत्यादयः। अधुना वदन्तु सर्वनामशब्दाः के भवन्ति। अस्तु वदन्तु। यः शब्दः संज्ञाशब्दस्य स्थाने प्रयुज्यते सः सर्वनामशब्दः इति कथ्यते। यथा अहं, त्वं, सः, सा, तत्। अति उत्तमम्। संज्ञा नामकरणं भवति, सर्वनाम नाम्नः स्थाने प्रयुज्यते। छात्राः, यदि भवन्तः संज्ञा सर्वनाम शब्दरूपाणि जानन्ति तर्हि एतदपि जानन्ति यत् एतेषां रूपाणि कथं वर्गीकृतानि भवन्ति। अस्तु, अहं स्मारयामि। एतेषां शब्दरूपाणि वर्णभेदेन अजन्तेषु हलन्तेषु लिङ्गभेदेन त्रिषु लिङ्गेषु वचनभेदेन त्रिषु वचनेषु विभक्तिभेदेन सप्तविभक्तिषु संबोधनसहितम् अष्ट इति च भवन्ति। छात्राः, यथा भवन्तः संज्ञा सर्वनाम शब्दरूपाणि पठितवन्तः तथैव अद्य वयं नूतनं विषयं संख्यावाचकानां शब्दानां रूपाणि पठिष्यामः। छात्राः, किं भवन्तः जानन्ति यत् संख्यावाचकः शब्दः कः भवति। यः शब्दः संख्यां बोधयति सः संख्यावाचकः शब्दः कथ्यते। आगच्छन्तु छात्राः, उदाहरणैः जानीमः। एकं चित्रं। भवन्तः अनुवदन्तु। शोभनं। द्वे पुस्तके, त्रीणि फलानि। बहुशोभनम्। एतेषु वाक्येषु एकं, द्वे, त्रीणि एते शब्दाः संख्यां बोधयन्ति। अतः एते संख्यावाचकाः शब्दाः। संख्यावाचकाः शब्दाः प्रायशः अन्यशब्दैः सह विशेषणरूपेण प्रयुज्यन्ते। अतः संख्यावाचकशब्दानां रूपाणि विशेष्यानुसारं त्रिषु लिङ्गेषु सर्वासु विभक्तिषु भवन्ति। परम् एतदपि अवधातव्यं यत् संख्यावाचकशब्दानां रूपाणि केवलम् एकतः चतुर्पर्यन्तं विद्यमानानां संख्यावाचकशब्दानाम् अर्थात् केवलं चतुर्णाम् एव शब्दानां चलन्ति। ततः अग्रे विद्यमानानां पञ्च, षट् आदि शब्दानां रूपाणि न चलन्ति। पञ्चादयः शब्दाः सर्वेषु लिङ्गेषु विभक्तिषु च प्रायः यथावत् एव तिष्ठन्ति। एतेषु रूपपरिवर्तनं न भवति। यथा पञ्च बालकाः, पञ्च बालिकाः, पञ्च वृक्षेषु, पञ्च लतासु। अत्र वयं द्रष्टुं शक्नुमः यत् भिन्नलिङ्गविभक्तिषु अपि संख्यावाचकशब्दाः यथावत् प्रयुक्ताः भवन्ति। तेषां रूपपरिवर्तनं न जातम्। छात्राः, किं भवन्तः संख्यावाचक शब्दरूपाणां किमपि अन्यत् वैशिष्ट्यं जानन्ति वा? अस्तु, चिन्तां मास्तु, अहं बोधयामि। संख्यावाचक शब्देषु एकतः चतुर्पर्यन्तं चतुर्णां शब्दानाम् एव रूपाणि भवन्ति इति वयं जानीमः। परं किं भवन्तः जानन्ति यत् एतेषां लिङ्गविभक्ति वचनभेदः कथं भवति? किमुक्तं? किञ्चित् जानन्ति। भवतु, चिन्ता नास्ति। बहु अर्थात् विस्तरेण अहं वदामि। ध्यानेन शृण्वन्तु।
एकादि चतुर्णामपि रूपाणि त्रिषु लिंगेषु विभक्तिषु च चलन्ति परम एतेषां वचन भेदः न भवति। आश्चर्यं मास्तु, बोधयामि तावत्। एक इति एकत्वबोधकः, अतः अस्य रूपाणि एकवचने एव चलन्ति। द्वित्वबोधकस्य द्वि इत्यस्य द्विवचने अथ च बहुत्वबोधकयोः त्रिचतुर् इत्येतयोः रूपाणि बहुवचने एव भवन्ति। पश्यन्तु, एकतः चतुर्पर्यन्त संख्यावाचक शब्दाः। एक अकारान्तः नित्यैकवचनान्तः त्रिषु लिंगेषु। एकः, एका, एकं। द्वि इकारान्तः नित्यद्विवचनान्तः त्रिषु लिंगेषु द्वौ, द्वे, द्वे। त्रि नित्य बहुवचनान्तः त्रिषु लिंगेषु त्रयः, तिस्रः, त्रीणि। चतुर् नित्य बहुवचनान्तः त्रिषु लिंगेषु चत्वारः पुल्लिंगे, चतस्रः स्त्रीलिंगे, चत्वारि नपुंसकलिंगे इति भवन्ति। आगच्छन्तु छात्राः, एतेषां शब्दरूपाणि वाक्यप्रयोगैः पठिष्यामः। लिंगम, एकवचनं, द्विवचनं, बहुवचनं। पुल्लिंगे एकः बालकः पठति, द्वौ बालकौ पठतः, त्रयः चत्वारः वा बालकाः पठन्ति। स्त्रीलिंगे एका बालिका पठति, द्वे बालिके पठतः, तिस्रः चतस्रः वा बालिकाः पठन्ति। नपुंसकलिंगे एकं मित्रं पठति, द्वे मित्रे पठतः, त्रीणि चत्वारि वा मित्राणि पठन्ति। छात्राः अत्र पश्यन्तु, बालकः पठति इति वाक्ये कर्तृपदं बालकसंज्ञाशब्दः पुल्लिङ्गः एकवचनम् अस्ति। अतः तेन सह आगतः संख्यावाचकशब्दः अपि बालकवत् पुल्लिङ्ग प्रथमा एकवचनम् एकः इति भवति। तथैव स्त्रीलिंगे सति बालिकावत् एका इति, नपुंसके सति मित्रवत् एकम् इति भवति। एते एकत्वविवक्षायाम् एकसंख्याबोधाय एकशब्दरूपाणि एकवचने एव त्रिषु लिंगेषु भवन्ति। छात्रा पुनः एकवारं, द्वित्वविवक्षायां द्वि इति संख्याबोधाय द्विवचने एव द्वौ पुल्लिंगे, द्वे स्त्रीलिंगे, द्वे नपुंसकलिंगे रूपाणि त्रिषु लिंगेषु भवन्ति। त्रि चतुर् इति संख्याबोधाय बहुवचने एव त्रयः चत्वारः पुल्लिंगे, तिस्रः चतस्रः स्त्रीलिंगे, त्रीणि चत्वारि नपुंसकलिंगे रूपाणि त्रिषु लिंगेषु भवन्ति। मन्ये अवगतं भवद्भिः प्रथमा विभक्तिः। अग्रे अहं वदामि, भवन्तः अपि मया सह ध्यानेन वाक्यानि पश्यन्तु, शृण्वन्तु, मनसि पठन्तु, अनुवदन्तु च। द्वितीया विभक्तिः। पुल्लिंगे अहम् एकं बालकं पश्यामि, अहं द्वौ बालकौ पश्यामि, अहं त्रीन् चतुरः बालकान् पश्यामि। स्त्रीलिंगे अहम् एकां बालिकां पश्यामि, अहं द्वे बालिके पश्यामि, अहं तिस्रः चतस्रः बालिकाः पश्यामि। नपुंसकलिंगे अहम् एकं मित्रं पश्यामि, अहं द्वे मित्रे पश्यामि, अहं
त्रीणि चत्वारि मित्राणि पश्यामि। एतेषु अपि वाक्येषु विशेष्यानुरूपं विशेषणरूपेण संख्याशब्दाः एकः, एका, एकं, द्वौ, द्वे, द्वे एवमेव त्रिचतुर् प्रयुक्ताः भवन्ति। एवमेव तृतीया विभक्तिः पुल्लिङ्गे एकेन बालकेन कार्यं क्रियते। द्वाभ्यां बालकाभ्यां कार्यं क्रियते। त्रिभिः चतुर्भिः बालकैः कार्यं क्रियते। स्त्रीलिङ्गे एकया बालिकया गीतं गीयते। द्वाभ्यां बालिकाभ्यां गीतं गीयते। तिस्रिभिः चतस्रिभिः बालिकाभिः गीतं गीयते। एवमेव नपुंसकलिङ्गे एकेन मित्रेण कार्यं क्रियते। द्वाभ्यां मित्राभ्यां कार्यं क्रियते। त्रिभिः चतुर्भिः मित्रैः कार्यं क्रियते। अत्र अपि पश्यन्तु छात्राः, विशेष्यानुरूपं विशेषणरूपेण संख्याशब्दाः प्रयुक्ताः। एवमेव चतुर्थी विभक्तिः पुल्लिङ्गे एकस्मै बालकाय पुस्तकं ददाति। द्वाभ्यां बालकाभ्यां पुस्तकं ददाति। त्रिभ्यः चतुर्भ्यः बालकेभ्यः पुस्तकं ददाति। स्त्रीलिङ्गे एकस्यै बालिकायै पुस्तकं ददाति। द्वाभ्यां बालिकाभ्यां पुस्तकं ददाति। त्रिभ्यः चतस्रिभ्यः बालिकाभ्यः पुस्तकं ददाति। नपुंसकलिङ्गे एकस्मात् मित्रात् भयं न भवति। द्वाभ्यां मित्राभ्यां भयं न भवति। त्रिभ्यः चतुर्भ्यः मित्रेभ्यः भयं न भवति। अग्रे पश्यन्तु, षष्ठी विभक्तिः पुल्लिङ्गे एकस्य बालकस्य पुस्तकम् अस्ति। द्वयोः बालकयोः पुस्तके स्तः। त्रयाणां चतुर्णां बालकानां पुस्तकानि सन्ति। स्त्रीलिङ्गे एकस्याः बालिकायाः माता अस्ति। द्वयोः बालिकयोः मातरौ स्तः। तिस्रीणां चतस्रीणां बालिकानां मातरः सन्ति। नपुंसकलिङ्गे एकस्य मित्रस्य गृहम् अस्ति। द्वयोः मित्रयोः गृहे स्तः। त्रयाणां चतुर्णां मित्राणां गृहाणि सन्ति। एवमेव सप्तमी विभक्तिः पुल्लिङ्गे एकस्मिन् बालके विश्वासः अस्ति। द्वयोः बालकयोः विश्वासः अस्ति। त्रिषु चतुर्षु बालकेषु विश्वासः अस्ति। स्त्रीलिङ्गे एकस्यां बालिकायां श्रद्धा अस्ति। द्वयोः बालिकयोः श्रद्धा अस्ति। तिस्रिषु चतस्रिषु बालिकासु श्रद्धा अस्ति। नपुंसकलिङ्गे एकस्मिन् मित्रे स्नेहः अस्ति। द्वयोः मित्रयोः स्नेहः अस्ति। त्रिषु चतुर्षु मित्रेषु स्नेहः अस्ति। एवं प्रकारेण सप्तसु विभक्तिषु एकशब्दस्य सर्वाणि रूपाणि अहं वदामि, भवन्तः अनुवदन्तु। वयं जानीमः यत् एकशब्दस्य रूपाणि एकवचने एव चलन्ति। अहम् एकशब्दस्य त्रिषु लिङ्गेषु एकैकस्याः विभक्तेः रूपाणि सहैव वदिष्यामि। भवन्तः
अनुवदन्तु। एकः एका एकम् इति प्रथमा, एकम् एकाम् एकम् इति द्वितीया, एकेन एकया एकेन इति तृतीया, एकस्मै एकस्यै एकस्मै इति चतुर्थी, एकस्मात् एकस्याः एकस्मात् इति पंचमी, एकस्य एकस्याः एकस्य इति षष्ठी, एकस्मिन् एकस्याम् एकस्मिन् इति सप्तमी। एवमेव द्वि त्रि चतुर् इत्यादीनां शब्दानाम् अपि रूपाणि स्मरन्तु। उक्तमपि केनचित् कुत्रचित् एकः छात्रः द्वे पुस्तके त्रीणि फलानि शोभनानि एवं संख्या प्रकाशन्ते संख्यावाचक शब्दकैः। भो छात्राः, एवं वयं संख्याशब्दानां शब्दरूपाणि सम्यक् अवगतवन्तः। गृहे अभ्यासं कुरुत। एवं शब्दरूपाणि ज्ञात्वा शुद्धवाक्यानि रचयितुं शक्नुमः। धन्यवादाः। संस्कृतं सरलं, संस्कृतं सुन्दरम्।